श्रीगणेशाय नमः। अस्य श्रीरामरक्षास्तोत्रमन्त्रस्य बुधकौशिकऋषिः श्रीसीतारामचन्द्रो देवता कन्दुकछन्दः सीताशक्तिः श्रीमद्हनुमानकीलकम् श्रीरामचन्द्रप्रीत्यर्थे रामरक्षास्तोत्रमन्त्रजपे विनियोगः। अथ ध्यानम् ध्यायेदाजान्माहम् युतशरधनुषं बद्धपद्मासनस्थम् पीतं वासोवसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नं वामाङ्कारुहसीता मुखकमलमिदल्लोचनं नीरदाभं नानालङ्कारदीप्तं ददतमुषितामण्डलं रामचन्द्रम् इति ध्यानं चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनम् ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनम् जानकीलक्ष्मणोपेतं जटामृतमण्डितं सासितूरधनुर्गाणं पाणिं रक्षं चरान्तकं स्वलीलया जगत्त्रातुम् आविर्भूतमिजं विभुम् रामरक्षाकटे प्राज्ञा पापग्निं सर्वकामदा शिरो मे राघवपातु बालं दशरथात्मजः कौसल्येयो दृशो पातु विश्वामित्रप्रियश्रुति घ्राणं पातु मुखत्रातामहं सौमित्रिवत्सलः जिह्वा विज्ञानदिः पातु कण्ठं भरतवन्दितः स्कन्दो दिव्यायुधः पातु भुजो भग्नेशमानुतः करो सीतापतिः पातु हृदयं जामदग्नजित् मध्यं पातु भरद्वांसी नाभिं जाम्बवदाश्रयः सुग्रीवेशपतिः पातु शक्तिनी हनुमत्प्रभु ऊरूरवुत्तमः पातु रक्षकुलविनाशकृत् जानुने सेतुकृत् पातु जङ्घे दशमुखान्तकः पादो विभीषणश्रीतः पातु रामोऽखिलं वपुः एतां रामबलोपेतां रक्षाय सुकृती पठेत् सचिरायुसुखी पुत्री विजयी विनयी भवेत् पातालभूतलव्योमचारिणं छद्मचारिणा न दृष्टमपि शक्तास्ते रक्षितं रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न निर्मितैर्पापैर्भुक्तिमुक्तिं च विन्दति जगच्चेत्रैकमन्त्रेण रामनाम्नाभिरक्षितं यः कण्ठे धारयेत् तस्य करस्था सर्वसिद्धयः वज्रपञ्जरनामेदं यो रामकवचं स्मरेत् अव्याहताज्ञ सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यथा स्वप्ने राम रक्षामि मां भरः तथा लिखितवान् प्रातः प्रबुद्धो भुजकौशिकः आरामकल्पवृक्षाणां वीराम सकलापदाम् अभिराम श्रीलोकानां राम श्रीमाश्रप्रभु करुणो रूपसम्पन्नो कुमारो महाबलो कुण्डलीकविशालाक्षो चिरकृष्णाञ्जनाम्बरो फलमूलाशिनो दान्तो तापसो ब्रह्मचारिणो पुत्रो दशरथस्येतो भ्रातरो रामलक्ष्मणौ शरण्यो सर्वसत्त्वानां श्रेष्ठो सर्वधनुष्मता रक्षकुलहन्तारो दायेतानो रघुत्तमौ आतसज्जदृशा विसस्पृशा भक्षया शुभनिसङ्गसङ्गिनौ रक्षणाय मम राम लक्ष्मणावग्रतः पति सदैव गच्छताम् सन्नद्धः कवची खड्गी चापबाणधरो युवा गच्छन्मनोरथोऽस्माकं रामः पातु स लक्ष्मणः रामो दाशरथी शूरो लक्ष्मणानुचरो बली काकुत्स्थः पुरुषः पूर्णः कौसल्येयो रघुत्तमः वेदान्तवेदयज्ञेश पुराणपुरुषोत्तमः जानकी वल्लभ श्रीमानप्रमेय पराक्रमः इत्येतानि जपे नित्यं मद्भक्तश्रद्धयान्वितः अश्वमेधादिकं पुण्यं सम्प्राप्नोति न संशयः रामं दूर्वादलक्ष्यामं पद्माक्षं पीतवाससं स्तुवन्ति नाम हृदये संसारिणो नरः रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरम्
काकुत्स्थं करुणार्णवं विप्रप्रियं भाजितं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रामयारिं रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीतायाः पतये नमः। श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रणकर्कश राम राम श्रीराम राम शरणं भव राम राम श्रीरामचन्द्र चरणो मनसा स्मरामि श्रीरामचन्द्र चरणो वचसा गुणामि श्रीरामचन्द्र चरणो शिरसा नमामि श्रीरामचन्द्र चरणो शरणं प्रपद्ये। माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्व मे रामचन्द्रो दयालु नान्यं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजा पुरतो मारुतिर्यस्य तौ वन्दे रघुनन्दनं लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये। मनोजवं मारुतितुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूतमुख्यं श्रीरामदूतं शरणं प्रपद्ये। पूज्यन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखा वन्दे वाल्मीकिकोकिलम् आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। अर्चनं भौमीजानाम् अर्चनं सुखसम्पदां तर्जनं मधुतानां राम रामेति गर्जनं रामो राजमणि सदा विजयते रामं रमेशं भजे रामेणाख्यता निशाचरचो रामाय तस्मै नमः। रामानास्ति परायणं परतरं रामः सदा सोऽस्म्यहं रामे चित्तलयः सदा भवतु मे भूनामुत्तर राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने। इति श्रीबुधकौशिकऋषिविरचितं श्रीरामरक्षास्तोत्रं सम्पूर्णम्। श्रीसीतारामचन्द्रार्पणमस्तु।